हरी बोला, हरी हरी बोला, हरी हरी बोला। तन्तो योगिनश्चैव पश्यन्तात्मानवस्थितं चक्रो प्राकृतात्मानो नैव पश्यन्ति चेतसः। यदादित्वं गतं तेजो जगदभासयतेऽखिलं यच्छन्द्रामसि यच्चाग्नौ तत्तेजो विद्धि मामगौ। कामा विश्वजभूतानि धारयामहमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः। प्राणपानः समायुक्ता पचमन्यं चतुर्विध सर्वश्च चाहं हृदि सन्निविष्टो मतस्मृतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेद चाहं द्वावैमो पुरुषो।